ओम शिवाय नमः। नमः। ओम शिवाय नमः। त्रयमूर्तये नमः। ओम शिवाय नमः। ईश्वराय नमः। ओम शिवाय नमः। सर्वज्ञाय नमः। ओम शिवाय नमः। परमात्मने नमः। ओम शिवाय नमः। रामस्योऽग्निलोचनाय नमः। ओम शिवाय नमः। महेशे नमः। ओम शिवाय नमः। नमः नमः। ओम शिवाय नमः। सोमाय नमः। ओम शिवाय नमः। पंचमुखाय नमः। ओम शिवाय नमः। सदाशिवाय नमः। ओम शिवाय नमः। विश्वेश्वराय नमः। ओम शिवाय नमः। वीरभद्राय नमः। ओम शिवाय नमः। गणानाथाय नमः। ओम शिवाय नमः। प्रजापतये नमः। ओम शिवाय नमः। वेदसे नमः। ओम शिवाय नमः। मनुष्याय नमः। ओम शिवाय नमः। गिरीशाय नमः। ओम शिवाय नमः। गिरिजेशाय नमः। ओम शिवाय नमः। कनकाय नमः। ओम शिवाय नमः। भुजङ्गभूषणाय नमः। ओम शिवाय नमः। गर्भाय नमः। ओम शिवाय नमः। गिरिधन्वने नमः। ओम शिवाय नमः। गिरिप्रियाय नमः। ओम शिवाय नमः। गिरिवाससे नमः। ओम शिवाय नमः। पुरारातये नमः। ओम शिवाय नमः। भगवते नमः। ओम शिवाय नमः। प्रणाधिपते नमः। ओम शिवाय नमः। मृत्युञ्जयाय नमः। ओम शिवाय नमः। सूक्ष्मतनवे नमः। ओम शिवाय नमः। जगद्रूपिणे नमः। ओम शिवाय नमः। जगद्गुरवे नमः। ओम शिवाय नमः। व्यामकेशाय नमः। ओम शिवाय नमः। महासेनजनकाय नमः। ओम शिवाय नमः। चारुविक्रमाय नमः। ओम शिवाय नमः। रुद्राय नमः। ओम शिवाय नमः। भूतपतये नमः। ओम शिवाय नमः। स्तनवे नमः। ओम शिवाय नमः। विद्याय नमः। ओम शिवाय नमः। दिगम्बराय नमः। ओम शिवाय नमः। मूर्तये नमः। ओम शिवाय नमः। आत्मने नमः। ओम शिवाय नमः। सात्विकाय नमः। ओम शिवाय नमः। विग्रहाय नमः। ओम शिवाय नमः। शाश्वताय नमः। ओम शिवाय नमः। परशवे नमः। ओम शिवाय राजाय नमः। नमः। ओम शिवाय नमः। पाशमोचकाय नमः। ओम शिवाय नमः। गरुडाय नमः। ओम शिवाय नमः। पशुपतये नमः। ओम शिवाय नमः। देवाय नमः। ओम शिवाय नमः। महादेवाय नमः। ओम शिवाय नमः। दिव्याय नमः। ओम शिवाय नमः। हरये नमः। ओम शिवाय नमः। पुष्पान्तिरे नमः। ओम शिवाय नमः। व्यग्राय नमः। ओम शिवाय नमः। दक्षध्वराय नमः। ओम शिवाय नमः। हराय नमः। ओम शिवाय नमः। भगनेत्रपते नमः। ओम शिवाय नमः। अव्यक्त्राय नमः। ओम शिवाय नमः। सहस्रपादे नमः। ओम शिवाय नमः। अनन्ताय नमः। ओम शिवाय नमः। तारकाय नमः। ओम शिवाय ओम नमः। हरिबसवेश्वराय नमः। ओम शिवाय ओम श्री नमः। मल्लिकार्जुनाय नमः। ओम शिवाय ओम नमः। सिद्धलिंगेश्वराय नमः। ओम शिवाय नमः। सिद्धेश्वराय नमः। ओम शिवाय नमः। श्री सर्वदेवताभ्यो नमः। गुरुदेवताभ्यो नमः। श्री श्री सोमशेखर शिवाचार्य देवताभ्यो नमः। अष्टोत्तराशतनामणिपूज्यं समर्पयामि। राजाधिराजाय प्रसय्य सायिने नमो वयं वै ईशवणाय कुर्महे। सामिं कामं कामकामाय मह्यं कामेश्वरो वै श्रवणो गदात्। कुबेराय वै श्रवणाय महादेवाय नमः। सर्वदेवताभ्यो नमः। गुरुदेवताभ्यो नमः। पुष्पाञ्जलिं समर्पयामि।